તમે પહેલીવાર આ ચેનલ પર આવ્યા હોય તો ચેનલ સબસ્ક્રાઇબ કરો, બેલ આઇકોન દબાવો આવનારી નવી વિડીયો માટે, અને જો આ વિડીયો પસંદ આવે તો લાઈક કરો અને તમારા સાથી મિત્રો અને ગ્રુપોમાં શેર કરો. ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। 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 ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं
सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं
सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तन्द्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सन्निका गर्भसम्भूतं तम्राहुं प्रणमाम्यहम्। ह्रीं मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं
सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ह्रीं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनम्। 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 सन्निकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्।